ओम श्री गणेशाय नमः। अथ श्री प्रदोष स्तोत्र। ब्रह्मा शिवार्चन विधिं विधिर्विदित्वा भक्त्या प्रदोष समये शिव पूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पंचाक्षराणि शिवनाम मनोहराणि। वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शङ्कर पदाम्बुज पूजनं च कृत्वा प्रदोष समये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूति पवित्र गात्रा। देवास्तावदुमासहाय चरणा भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमेश्च चन्दनवरे सम्पूज्य जातोत्सवाः। तत्पूजा विरतः कदापि न भवन्त्येवामृतास्वादने को वा शाद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथ नाथ चरणां भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुरवीर्यान् दुरदृष्टिकोटिघटितान् जारोपजारोद्भवान्। मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं यः सायं त्रिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः संगाराधन साधनादिविमुखो भूभाररूपः परं तदवंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्ड प्रलयः प्रदोष समये यः शङ्करानर्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शुनकजा जातापि सारासभेः। ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी सत्सोदरो ब्राह्मणः तत्सन्तान समृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवा द्यभ्युच्चयः सन्ततम्। तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरैर्हरशङ्कर स्मरहर त्राहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमा कान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैर्मन्दविलसद् गन्धैर्मन्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पुरादरास्वादन व्यासक्ता शिवलिङ्गपूजनमहो साहस्य सायं मुहुः
वासः शान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्षमां रक्षं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयः सायं वधूसंयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्ञाज्ञान्नवरैर्पारमधुरैर्नाट्यादिभिश्चान्वः सायंकाल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमपुत्पेत्य गर्भजनित क्लेशं च सम्प्राप्यते संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवेः लोके शङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत् तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवहा धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् भालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहो रात्रं च योनीयतां किं तः सायमुसाहसाय चरणां भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनं सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शङ्करः तदवन्नान्यविशेषकारणनियमाचारः सतुष्यत्यपि तस्मात् सायमुमासहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शङ्कर पदाम्बुजपूजनं च कृत्वा प्रदोष समये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूति पवित्रगात्रा देवास्तावदुमासहाय चरणा भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तत्पूजाविरतः कदापि न भवन्त्येवामृतास्वादने को वा शाद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथ नाथ चरणां भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुरमुखान् दुरवीर्यान् दुरदृष्टिकोटिघटितान् जारोपजारोद्भवान् मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः
संगाराधन साधनादि विमुखो भूभार रूपः परम तदवंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्मांड प्रलय प्रदोष समये यः शंकरा नरचकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शुनकजा जातापि सारासभेः ब्रह्मांडानि पुनाति शंकर परः सायं शिवाराधकः तत्तातः सुकृति सती च जननी सत्सोदरो ब्राह्मणः तत्संतान समृद्धिरप्यनुदिनं तस्या विवृद्धिः सदा संतोषैर्धन धान्य दार विभवा द्यभ्युच्चयः संततम् तत्पादाब्जरजः परम शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिंग पूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरैर्हर शंकर स्मर हर त्राहीत्यमन्दोत्सवः संगस्तेन ममास्तु संततमुमा कान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैर्मन्दविलसद् गन्धैर्मन्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शंकर नाम रूप सुसुधा पुरादरा स्वादन व्यासक्ता शिवलिंग पूजन महोत् साहस्य सायं मुहुः वासः शान्मम तस्य मंदिरवरे यः सायमीशार्चना नंदापार तरंग संग ततनुर्भूति प्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्षमां रक्षं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्जान्नवरैर्पारमधुरैर्नाट्यादिभिश्चान्वः सायंकाल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमपुत्पेत्य गर्भजनित क्लेशं च सम्प्राप्यते संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवेः लोके शंकर संगतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत् तत्संगतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवहा धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् भालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहो रात्रं च योनीयतां किं तः सायमुसाहसाय चरणां भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं दुर्भगो
न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम् सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शंकरः तदवन्नान्य विशेष कारणीयमा चारः सतुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिव पूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पंचाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शंकर पदाम्बुज पूजनं च कृत्वा प्रदोष समये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूति पवित्र गात्रा देवास्तावदुमा सहाय चरणा भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमैश्च चन्दनवरे संपूज्य जातोत्सवाः तत्पूजा विरतः कदापि न भवन्त्येवामृतास्वादने को वा शाद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथ नाथ चरणां भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुरमुखान् दुरवीर्यान् दुरदृष्टिकोटिघटितान् जारोपजारोद्भवान् मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं पापिष्ठाति वरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं यः सायं पिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः संगाराधन साधनादिविमुखो भूभाररूपः परं तदवंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्मांड प्रलयः प्रदोष समये यः शंकरानर्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शुनकजा जातापि सारासभैः ब्रह्माण्डानि पुनाति शंकर परः सायं शिवाराधकः तत्तातः सुकृती सती च जननी सत्सोदरो ब्राह्मणः तत्सन्तान समृद्धिरप्यनुदिनं तस्या विवृद्धिः सदा संतोषैर्धन धान्य दार विभवा द्यभ्युच्चयः सन्ततम् तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिंग पूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरैर्हर शंकर स्मर हर त्राहीत्यमन्दोत्सवः संगस्तेन ममास्तु सन्ततमुमा कान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैर्मन्दविलसद् गन्धैर्मन्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे
यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पुरादरास्वादन व्यासक्ता शिवलिङ्गपूजनमहोत् साहस्य सायं मुहुः वासः शान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्षमां रक्षं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयः सायं वधूसंयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्जान्नवरैर्पारमधुरैर्नाट्यादिभिश्चान्वः सायंकाल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भी पाकमपुत्पेत्य गर्भजनित क्लेशं च सम्प्राप्यते संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवे लोके शङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत् तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवहा धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् भालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहो रात्रं च योनीयतां किं तः सायमुसाहसाय चरणां भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनं सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शङ्करः तदवन्नान्यविशेषकारनियमाचारः सतुष्यत्यपि तस्मात् सायमुमासहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शङ्कर पदाम्बुजपूजनं च कृत्वा प्रदोष समये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूति पवित्रगात्रा देवास्तावदुमासहाय चरणा भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तत्पूजा विरतः कदापि न भवन्त्येवामृतास्वादने को वा शाद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथ नाथ चरणां भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान्
दुरवीर्यान् दुरदृष्टिकोटिघटितान् जारोपजारोद्भवान् मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवम् पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखम् यः सायं पिवलिङ्गसङ्गरगितः कार्यान्तरव्यापृतः संगाराधन साधनादिविमुखो भूभाररूपः परम् तदवंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्ड प्रलयः प्रदोष समये यः शङ्करानर्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शुनकजा जातापि सारासभेः ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी सत्सोदरो ब्राह्मणः तत्सन्तान समृद्धिरप्यनुदिनं तस्या विवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवा द्यभ्युच्चयः सन्ततम् तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरैर्हरशङ्कर स्मरहर त्राहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमा कान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैर्मन्दविलसद् गन्धैर्मन्दान्विते कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पुरादरास्वादन व्यासक्ता शिवलिङ्गपूजनमहोत् साहस्य सायं मुहुः वासः शान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्षमां रक्षं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयः सायं वधूसंयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्जान्नवरैर्पारमधुरैर्नाट्यादिभिश्चान्वः सायंकाल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम् कुम्भीपाकमपुत्पेत्य गर्भजनित क्लेशं च सम्प्राप्यते संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवेः लोके शङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत् तत्सङ्गतेस्तत्फलम् सायस्यास्ति स एव भाग्यनिवहा
धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् भालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहो रात्रं च योनीयतां किं तः सायमुसाहसाय चरणां भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनं सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शंकरः तदवन्नान्यविशेषकारनियमाचारः सतुष्यत्यपि तस्मात् सायमुमासहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि।